अथोपयन्त्रा सदृशेन युक्तां स्कन्देन साक्षादिव देवसेनां स्वसारमादाय विदर्भनाथः पुरप्रवेशाभिमुखो बभूव। अथेति अथ विदर्भनाथो भोजः सदृशेन उपयन्त्रा वरेण युक्ताम् अतएव साक्षात् प्रत्यक्षतुल्ययोः इत्यमरः स्कन्देन युक्ताम् देवसेनामिव। देवसेना नाम देवपुत्री स्कन्दपत्नी तामिव स्थिताम् स्वसारं भगिनीम् इन्दुमतीमादाय गृहीत्वा पुरप्रवेशाभिमुखो बभूव। उपजातिवृत्तं सर्गेऽस्मिन्। सेनानिवेशान् पृथिवीक्षितोऽपि जग्मुर्विभातग्रहमन्दभासः भोज्यां प्रतिव्यर्थमनोरथत्वात् रूपेषु वेशेषु च साभ्यसूयाः। सेनेति भोजस्य राज्ञः गोत्रापत्यं स्त्री भोज्या ताम् इन्दुमतीं प्रति व्यर्थमनोरथत्वात् रूपेषु आकृतिषु वेशेषु नेपथ्येषु च साभ्यसूया वृथेति निन्दन्तः। किञ्च विभाते प्रातःकाले ये ग्रहाः चन्द्रादयः ते इव मन्दभासः क्षीणकान्तयः पृथिवीक्षितो नृपाः अपि सेनानिवेशान् शिबिराणि जग्मुः। ननु क्रुद्धाश्चेद्युध्यन्ताम् तत्राह। सान्निध्ययोगात् किल तत्र शच्याः स्वयंवरक्षोभकृतामभावः काकुत्स्थमुद्दिश्य समत्सरोऽपि शशामतेन क्षितिपाललोकः। सान्निध्ययोगादिति तत्र स्वयंवरक्षेत्रे शच्याः इन्द्राण्याः सन्निधिरेव सान्निध्यम् तस्य योगात् सद्भावाद् हेतोः स्वयंवरस्य क्षोभकृताम् विघ्नकारिणाम् अभावः किलेति स्वयंवरविघातकाः शच्या विनाश्यन्ते इति आगमसूचनार्थम्। तेन हेतुना काकुत्स्थम् अजम् उद्दिश्य समत्सरोऽपि सवैरोऽपि क्षितिपाललोकः शशाम नाक्षुभ्यत्। तावत्प्रकीर्णाभिनवोपचारम् इन्द्रायुधद्योतिततोरणाङ्कम् वरः स वध्वा सह राजमार्गम् प्राप ध्वजच्छायनिवारितोष्णम्। तावदिति यावत्तावच्च साकल्ये इत्यमरः। तावत्प्रकीर्णाः साकल्येन प्रसादिताः अभिनवा नूतना उपचाराः पुष्पप्रकरादयो यस्य तं तथोक्तम्। इन्द्रायुधानीव ज्योतितानि प्रकाशितानि तोरणानि अंकाः चिह्नानि यस्य तं ध्वजानां छाया ध्वजच्छायम् छाया बाहुल्ये इति नपुंसकत्वम्। तेन निवारितः उष्णः आतपः यत्र तं तथा राजमार्गं स वरो वोढा वध्वा सह प्राप विवेश। ततस्तदालोकनतत्पराणां सौधेषु चामीकरजालवत्सु बभूवुरित्थं पुरसुन्दरीणां त्यक्तान्यकार्याणि विचेष्टितानि। ततः इति
తతస్తదనంతరం చామీకరజాలవత్సు సౌవర్ణగవాక్షయుక్తేషు సౌధేషు తస్య అజస్య ఆలోకనే తత్పరాణాం ఆసక్తానాం పురసుందరీణాం ఇత్థం వక్ష్యమాణ ప్రకారాణి త్యక్తాని అన్యకార్యాణి కేశబంధనాదీని యేషు తాని విచేష్టితాని వ్యాపారాః నపుంసకే భావేక్తః బభూవుః తాన్యేవాహ పంచభిః శ్లోకైః ఆలోకమార్గం సహసా వ్రజంత్యా కయాచిదుద్వేష్టనవాంతమాల్యః బంధుం న సంభావిత ఏవ తావత్ కరేణ రుద్ధోపి చ కేశపాశః ఆలోకమార్గమితి సహసా ఆలోకమార్గం గవాక్షపథం వ్రజంత్యా కయాచిత్ కామిన్యా ఉద్వేష్టన వాంతమాల్యః ఉద్వేష్టనో ద్రుతగతివశాత్ ఉన్ముక్తబంధనః అత ఏవ వాంతమాల్యో బంధవిశ్లేషేణ ఉద్గీర్ణమాల్యః కరేణ రుద్ధో గృహీతోపి చ కేశపాశః కేశకలాపః పాశః పక్షశ్చ హస్తశ్చ కలాపార్థాః కచాత్పరే ఇత్యమరః తావద్ ఆలోకమార్గప్రాప్తిపర్యంతం బంధుం బంధనార్థం న సంభావితో న చింతిత ఏవ ప్రసాధికాలంబితమగ్రపాదం ఆక్షిప్య కాచిద్రవరాగమేవ ఉత్సృష్టలీలాగతిరాగవాక్షాత్ అలక్తకాంకాం పదవీం తతాన ప్రసాధికాలంబితమితి కాచిత్ ప్రసాధికయా అలంకర్త్ర్యా ఆలంబితం రంజనార్థం ధృతం ద్రవరాగం ఏవ ఆర్ద్రాలక్తకమేవ అగ్రశ్చ అసౌ పాదశ్చ ఇతి అగ్రపాద ఇతి కర్మధారయ సమాసః హస్తాగ్రాగ్రహస్తాదయో గుణగుణినోః భేదాభేదాభ్యాం ఇతి వామనః తమాక్షిప్య ఆకృష్య ఉత్సృష్టలీలాగతిః త్యక్తమందగమనా సతీ ఆగవాక్షాత్ గవాక్షపర్యంతం పదవీం పంధానం అలక్తకాంకాం లాక్షారాగచిహ్నాం తతాన విస్తారయామాస విలోచనం దక్షిణమంజనేన సంభావ్య తద్వంచితవామనేత్ర తథైవ వాతాయన సన్నికర్షం యయౌ శలాకామపరావహంతి విలోచనమితి అపరా స్త్రీ దక్షిణం విలోచనం అంజనేన సంభావ్య అలంకృత్య సంభ్రమాదితి భావః తద్వంచితం తేన అంజనేన వర్జితం వామనేత్రం యస్యాః సా సతీ తథైవ శలాకాం అంజనతూలికాం వహంతి సతీ వాతాయన సన్నికర్షం గవాక్షసమీపం యయౌ దక్షిణగ్రహణం సంభ్రమాత్ వ్యుత్క్రమకరణద్యోతనార్థం సవ్యం హి పూర్వం మనుష్యా అంజతే ఇతి శ్రుతేః జాలాంతరప్రేషితదృష్టిరన్యా ప్రస్థానభిన్నాం నబబంధనీవీం నాభిప్రవిష్టాభరణప్రభేణ హస్తేన తస్థావలంబ్యవాసః జాలాంతరేతి అన్యా స్త్రీ జాలాంతర ప్రేషిత దృష్టి గవాక్షమధ్య ప్రేరిత దృష్టి సతీ ప్రస్థానేన గమనేన భిన్నాం త్రుటితాం నీవీం వసనగ్రంథిం నీవీ
परिपणे ग्रन्थौ स्त्रीणां जघनवाससि इति विश्वः न बबन्ध किन्तु नाभिप्रविष्टा आभरणानां कङ्कणादीनां प्रभा यस्य तेन प्रभैव नाभेः आभरणम् अभूत् इति भावः। हस्तेन वासः अवलम्ब्य गृहीत्वा तस्थौ अर्धाञ्जिता सत्वरमुत्थितायाः पदे पदे दुर्निमिते गलन्ति कस्याश्चिदासीद्रशना तदानीम् अङ्गुष्ठमूलार्पितसूत्रशेषा। अर्धाञ्जितेति सत्वरमुत्थितायाः कस्याश्चिद् अर्धाञ्चिता मणिभिः अर्धगुम्फिता दुर्निमिते सम्भ्रमात् उत्क्षिप्ते डुमिङ् प्रक्षेपणे इति धातोः कर्मणि क्तः पदे पदे प्रतिपदम् वीप्सायां द्विर्भावः गलन्ति गलद्रत्नासती रशना मेखला तदानीं गमनसमये अङ्गुष्ठमूले अर्पितं सूत्रमेव शेषो यस्याः सा आसीत्। तासां मुखैरासवगन्धगर्भैः व्याप्तान्तराः सान्द्रकुतूहलानां विलोलनेत्रभ्रमरैर्गवाक्षाः सहस्रपत्राभरणा इवासन्। तासामिति तदानीं सान्द्रकुतूहलानां तासां स्त्रीणाम् आसवगन्धो गर्भे येषां तैः विलोलानि नेत्राण्येव भ्रमराः येषां तैः मुखैः व्याप्तान्तराः छन्नावकाशाः गवाक्षाः सहस्रपत्राभरणा इव कमलालङ्कृता इव सहस्रपत्रं कमलम् इत्यमरः आसन्। ताराघवं दृष्टिभिरापिबन्त्यः नार्यो न जग्मुर्विषयान्तराणि तथा हि शेषेन्द्रियवृत्तिरासां सर्वात्मना चक्षुरिव प्रविष्टा। ता इति ता नार्यः रघोरपत्यं राघवम् अजम् तस्यापत्यमिति अण्प्रत्ययः दृष्टिभिः आपिबन्त्यः अतितृष्णया पश्यन्त्यः विषयान्तराणि अन्यान् विषयान् न जग्मुः न विविदुः इत्यर्थः। तथा हि आसां नारीणां शेषेन्द्रियवृत्तिः चक्षुर्व्यतिरिक्त श्रोत्रादीन्द्रियव्यापारः सर्वात्मना स्वरूपकार्त्स्न्येन चक्षुः प्रविष्टेव श्रोत्रादीनि इन्द्रियाणि स्वातन्त्र्येण ग्रहणाशक्तेः चक्षुरेव प्रविश्य कौतुकात् स्वयम् अपि एनम् उपलभन्ते किमु अन्यथा स्वस्वविषयाधिगमः किं न स्यादिति भावः। शृण्वन् कथाः श्रोत्रसुखाः कुमारः इति वक्ष्यति ताः कथयति स्थाने इत्यादिभिः त्रिभिः। स्थाने वृता भूपतिभिः परोक्षैः स्वयंवरं साधुममंस्तभोज्या पद्मेव नारायणमन्यथासौ लभेत कान्तं कथमात्मतुल्यम्। स्थान इति भोज्या इंदुमती परोक्षैः अदृष्टैः भूपतिभिः वृता ममैव इयमिति प्रार्थितापि स्वयंवरमेव साधुं हितम् अमंस्त मेने न तु परोक्षमेव कञ्चित् प्रार्थकं वव्रे। स्थाने युक्तमेतद् युक्ते द्वे साम्प्रतं स्थाने इत्यमरः
कुतः अन्यथा स्वयंवराभावे असौ इन्दुमती पद्ममस्याः अस्ति इति पद्मा लक्ष्मीः अर्ष आदिभ्योच् इति अच् प्रत्ययः नारायणमिव आत्मतुल्यं स्वानुरूपं कान्तं पतिं कथं लभेत न लभेतैव सदसद्विवेक असौकर्यादिति भावः परस्परेण स्पृहणीयशोभं न चेदिदं द्वन्द्वमयोजयिष्यत् अस्मिन् द्वये रूपविधानयत्नः पत्युः प्रजानां वितथो भविष्यत् परस्परेणेति स्पृहणीयशोभं सर्वाशास्य सौन्दर्यमिदं द्वन्द्वं मिथुनं द्वन्द्वं रहस्य इत्यादिना निपातः परस्परेण नायोजयिष्यच्चेत् न योजयेत् यदि तर्हि प्रजानां पत्युः विधातुः अस्मिन् द्वये द्वन्द्वे रूपविधानयत्नः सौन्दर्यनिर्माणप्रयासः वितथः विफलः अभविष्यत् एतादृश अनुरूपस्त्रीपुंसान्तराभावात् इति भावः लिङ् निमित्ते लृङ् क्रियातिपत्तौ इति लृङ् कुतश्चित् कारणवैगुण्यात् क्रियायाः अनभिनिष्पत्तिः क्रियातिपत्तिः इति वृत्तिकारः रतिस्मरौ नूनमिवावभूतां राज्ञां सहस्रेषु तथा हि बाला गतेयमात्मप्रतिरूपमेव मनो हि जन्मान्तरसङ्गतिज्ञम् रतिस्मराविति रतिस्मरौ यौ नित्यसहचरौ इति अभिप्रायः नूनं तौ एव इयं च अयं च इमौ दम्पती अभूताम् एतद्रूपेण उत्पन्नौ कुतः तथा हि इयं बाला राज्ञां सहस्रेषु राजसहस्रमध्ये सत्यपि व्यत्यासकारणे इति भावः आत्मप्रतिरूपं स्वतुल्यमेव तुल्यसङ्काशनीकाश प्रकाश प्रतिरूपकाः इति दण्डी गता प्राप्ता तदपि कथं जातम् अत आह हि यस्मात् मनः जन्मान्तरसङ्गतिज्ञं भवति तदेव इदमिति प्रत्यभिज्ञाभावेऽपि वासनाविशेषवशात् अनुभूतार्थेषु मनःप्रवृत्तिः अस्ति इत्युक्तम् जन्मान्तरसाहचर्यमेव अत्र प्रवर्तकमिति भावः इत्युद्गताः पौरवधूमुखेभ्यः शृण्वन् कथाश्रोत्रसुखाः कुमारः उद्भासितं मङ्गलसंविधाभिः सम्बन्धिनः सद्मसमाससाद इति स्थाने वृता इत्याद्युक्तप्रकारेण पौरवधूमुखेभ्यः उद्गताः उत्पन्नाः श्रोत्रयोः सुखा मधुराः सुखशब्दो विशेष्य निघ्नः पापपुण्यसुखादि च इत्यमरः कथाः गिरः शृण्वन् कुमारः अजः मङ्गलसंविधाभिः मङ्गलरचनाभिः उद्भासितं शोभितं सम्बन्धिनः कन्यादायिनः सद्मगृहं समाससाद प्राप ततोऽवतीर्याशु करेणुकायाः सकामरूपेश्वरदत्तहस्तः वैदर्भनिर्दिष्टमथो विवेश नारीमनांसीव चतुष्कमन्तः तत इति ततः
अनन्तरं करेणुकायाः हस्तिन्याः सकाशात् आशु शीघ्रम् अवतीर्य कामरूपेश्वरे दत्तो हस्तो येन सः अजः। अथ अनन्तरं वैदर्भेण निर्दिष्टं प्रदर्शितम् अन्तश्चतुष्कं चत्वरं नारीणां मनांसीव विवेश। महार्हसिंहासनसंस्थितोऽसौ सरत्नमर्घ्यं मधुपर्कमिश्रम् भोजोपनीतं च दुकूलयुग्मं जग्राहसार्धं वनिताकटाक्षैः। महार्हेति महार्हसिंहासने संस्थितः असौ अजः भोजेन उपनीतं रत्नैः सहितं सरत्नं मधुपर्कमिश्रम् अर्घ्यं पूजासाधनद्रव्यं दुकूलयोः चौमयोः युग्मञ्च वनिताकटाक्षैः अन्यस्त्रीणाम् अपाङ्गदर्शनैः सार्धं जग्राह गृहीतवान्। दुकूलवासाः स वधूसमीपम् निन्ये विनीतैरवरोधरक्षैः वेलासकाशं स्फुटफेनराजिः नवैरुदन्वानिव चन्द्रपादैः। दुकूलवासा इति दुकूलवासाः सः अजः विनीतैः नम्रैः अवरोधरक्षैः अन्तःपुराधिकृतैः वधूसमीपं निन्ये। तत्र दृष्टान्तः स्फुटफेनराजिः उदन्वान् समुद्रो नवैः नूतनैः चन्द्रपादैः चन्द्रकिरणैः वेलायाः सकाशं समीपमिव पूर्णदृष्टान्तोऽयम्। तत्रार्चितो भोजपतेः पुरोधाः हुत्वाग्निमाज्यादिभिरग्निकल्पः तमेव चाधाय विवाहसाक्ष्ये वधूवरौ सङ्गमयाञ्चकार। तत्रेति तत्र सद्मनि अर्चितः पूजितः अग्निकल्पः अग्नितुल्यः भोजपतेः भोजदेशाधीश्वरस्य पुरोधाः पुरोहितः पुरोधास्तु पुरोहितः इत्यमरः आद्यादिभिः द्रव्यैः अग्निं हुत्वा तमेव च अग्निं विवाहसाक्ष्य आधाय साक्षिणं च कृत्वा इत्यर्थः। वधूवरौ संगमयाञ्चकार योजयामास। हस्तेन हस्तं परिगृह्य वध्वाः स राजसूनुः सुतरां चकासे अनन्तराशोकलताप्रवालं प्राप्येव चूतः प्रतिपल्लवेन। हस्तेनेति स राजसूनुः हस्तेन स्वकीयेन वध्वाः हस्तं परिगृह्य अनन्तरायाः सन्निहितायाः अशोकलतायाः प्रवालं पल्लवं प्रतिपल्लवेन स्वकीयेन प्राप्य चूतः आम्रः इव सुतरां चकाशे। आसीद्वरः कण्टकितप्रकोष्ठः स्विन्नाङ्गुलिः संववृते कुमारी तस्मिन् द्वये तत्क्षणमात्मवृत्तिः समं विभक्तेव मनोभवेन। आसीदिति वरः कण्टकितः पुलकितः प्रकोष्ठो यस्य स आसीत् सूच्यग्रे क्षुद्रशत्रौ च रोमहर्षे च कण्टकः इत्यमरः। कुमारी खिन्नाङ्गुलिः
संववृते बभूव अत्र उत्प्रेक्ष्यते तस्मिन् द्वये मिथुने तत्क्षणम् आत्मवृत्तिः सात्विकोदयरूपा वृत्तिः मनोभवेन कामेन समं विभक्तेव पृथक्कृतेव प्राक्सिद्धस्यापि अनुरागसाम्यस्य सम्प्रति तत्कार्यदर्शनात् पाणिस्पर्शकृतत्वम् उत्प्रेक्ष्यते अत्र वात्स्यायनः कन्या तु प्रथमसमागमे खिन्नाङ्गुलिः खिन्नमुखी च भवति पुरुषस्तु रोमाञ्चितो भवति एभिः अनयोर्भावं परीक्षेत इति स्त्रीपुरुषयोः स्वेदरोमाञ्चाभिधानं सात्विकमात्रोपलक्षणम् न तु प्रतिनियमो विवक्षितः एभिरिति बहुवचनसामर्थ्यात् एवं सति कुमारसम्भवे रोमोद्गमः प्रादुरभूत् उमायाः स्विन्नाङ्गुलिः पुङ्गवकेतुरासीत् इति व्युत्क्रमवचनं न दोषायेति वृत्तिस्तयोः पाणिसमागमेन समं विभक्तेव मनोभवस्य इति अपरार्धस्य पाठान्तरे व्याख्यानान्तरम् पाणिसमागमेन पाण्योः संस्पर्शेन कर्त्रा तयोः वधूवरयोः मनोभवस्य वृत्तिः स्थितिः समं विभक्तेव समीकृतेव इत्यर्थः तयोरपाङ्गप्रतिसारितानि क्रियासमापत्तिनिवर्तितानि ह्रीयन्त्रणाम् आनशिरे मनोज्ञाम् अन्योन्यलोलानि विलोचनानि तयोरिति अपाङ्गेषु नेत्रप्रान्तेषु प्रतिसारितानि प्रवर्तितानि क्रिययोः निरीक्षणलक्षणयोः समापत्त्या यदृच्छासङ्गत्या निवर्तितानि प्रत्याकृष्टानि अन्योन्यस्मिन् लोलानि सतृष्णानि लोलश्चलसतृष्णयोः इत्यमरः तयोः दम्पत्योः विलोचनानि दृष्टयः मनोज्ञां रम्यां ह्रियानिमित्तेन यन्त्रणां संकोचम् आनशिरे प्रापुः प्रदक्षिणप्रक्रमणात् कृशानोः उदर्चिषः तन्मिथुनं चकासे मेरोरुपान्तेष्विव वर्तमानम् अन्योन्यसंसक्तमहस्त्रियामम् प्रदक्षिणेति तन्मिथुनम् उदर्चिषः उन्नतज्वालस्य कृशानोः वह्नेः प्रदक्षिणप्रक्रमणात् प्रदक्षिणीकरणात् मेरोरुपान्तेषु समीपेषु वर्तमानम् आवर्तमानम् मेरुं प्रदक्षिणीकुर्वत् इत्यर्थः अन्योन्यसंसक्तम् परस्परसङ्गतम् मिथुनस्यापि एतद्विशेषणम् अहश्च त्रियामा च अहस्त्रियामम् रात्रिन्दिवमिव समाहारे द्वन्द्वैकवद्भावः चकासे दिदीपे नितम्बगुर्वी गुरुणा प्रयुक्ता वधूर्विधातृप्रतिमेन तेन चकार सा मत्तचकोरनेत्रा लज्जावती लाजविसर्गमग्नौ नितम्बगुर्वीति नितम्बेन गुर्वी अलघ्वी दुर्धरालघुनोर्गुर्वी इति शाश्वतः विधातृप्रतिमेन ब्रह्मतुल्येन तेन गुरुणा याजकेन प्रयुक्ता जुहुधीति नियुक्ता मत्तचकोरस्येव नेत्रे यस्याः सा लज्जावती सा वधूः अग्नौ लाजविसर्गं चकार
हविष्यमी पल्लवलाजगन्धी पुण्यः कृशानोरुदियाय धूमः कपोलसंसर्पि शिखः स तस्याः मुहूर्तकर्णोत्पलतां प्रपेदे। हविरिति हविषः आद्यादेः शमीपल्लवानां लाजानां च गन्धः अस्यास्तीति हविष्यमीपल्लवलाजगन्धी शमीपल्लवमिश्रान् लाजान् अंजलिना वपति इति कात्यायनः। पुण्यो धूमः कृशानोः पावकादुदियाय उद्भूतः कपोलयोः संसर्पिणी प्रसरणशीला शिखा यस्य स तथोक्तः स धूमः तस्याः वध्वाः मुहूर्तं कर्णोत्पलतां कर्णाभरणतां प्रपेदे। तदञ्जनक्लेदसमाकुलाक्षं प्रम्लानबीजाङ्कुरकर्णपूरं वधूमुखं पाटलगण्डलेखम् आचारधूमग्रहणाद् बभूव। तदिति तद्वधूमुखमाचारेण प्राप्ताद् धूमग्रहणात् अंजनस्य क्लेदः अंजनक्लेदः अंजनमिश्र बाष्पोदकम् इत्यर्थः। तेन समाकुलाक्षं प्रम्लानः बीजाङ्कुरः यवाङ्कुर एव कर्णपूरः अवतंसः यस्य तत्पाटलगण्डलेखम् अरुणगण्डस्थलञ्च बभूव। तौ स्नातकैर्बन्धुमताचराज्ञा पुरन्ध्रिभिश्च क्रमशः प्रयुक्तम् कन्याकुमारौ कनकासनस्थौ आर्द्राक्षतारोपणमन्वभूताम्। ताविति कनकासनस्थौ तौ कन्याकुमारौ स्नातकैः गृहस्थविशेषैः स्नातकस्तु आप्लुतो व्रती इत्यमरः। बन्धुमता बन्धुपुरस्सरेण इत्यर्थः। राज्ञा च पुरन्ध्रिभिः पतिपुत्रवतीभिः नारीभिश्च क्रमशः प्रयुक्तं स्नातकादीनां पूर्वपूर्ववैशिष्ट्यात् क्रमेण कृतम् आर्द्राक्षतानाम् आरोपणम् अन्वभूताम् अनुभूतवन्तौ। इति स्वसुर्भोजकुलप्रदीपः सम्पाद्य पाणिग्रहणं स राजा महीपतीनां पृथगर्हणार्थं समादिदेशाधिकृतानधिश्रीः। इति अधिश्रीः अधिकसम्पन्नः भोजकुलप्रदीपः स राजा इति स्वसुः इन्दुमत्याः पाणिग्रहणं विवाहं सम्पाद्य कारयित्वा महीपतीनां राज्ञां पृथक् एकैकशः अर्हणार्थं पूजार्थम् अधिकृतान् अधिकारिणः समादिदेश आज्ञापयामास। लिङ्गैर्मुदः संवृतविक्रियास्ते हरदाः प्रसन्ना इव गूढनक्राः वैदर्भमामन्त्र्य ययुस्तदीयां प्रत्यर्प्य पूजामुपदाच्छलेन। लिङ्गैरिति मुदः सन्तोषस्य लिङ्गैश्चिह्नैः कपटहासादिभिः संवृतविक्रियाः निगूहितमत्सराः अत एव प्रसन्ना बहिः निर्मला गूढनक्राः अन्तर्लीनग्राहाः ह्रदाः इव स्थितास्ते नृपाः वैदर्भं भोजम् आमन्त्र्य आपृच्छ्य
तदीयां वैदर्भीयां पूजाम् उपदाच्छलेन उपायनमिषेण प्रत्यर्प्य ययुः गतवन्तः। स राजलोकः कृतपूर्वसंवित् आरम्भसिद्धौ समयोपलभ्यम् आदास्यमानः प्रमदामिषं तत् आवृत्य पन्थानमजस्य तस्थौ। स इति आरम्भसिद्धौ कार्यसिद्धौ विषये पूर्वं कृता कृतपूर्वा सुप्सुपेति समासः। कृतपूर्वा संवित् संकेतो मार्गावरोधरूपः उपायो येन स तथोक्तः। संविद् युद्धे प्रतिज्ञायां संकेताचार नामसु इति केशवः। स राजलोकः समयोपलभ्यम् अजप्रस्थानकाले लभ्यम् तदा तस्य एकाकित्वात् इति भावः। समरोपलभ्यमिति पाठे युद्धसाध्यम् इत्यर्थः। तत्प्रमदैव आमिषं भोग्यवस्तु आमिषं त्वस्त्रियां मांसे तथा स्यात् भोग्यवस्तुनि इति केशवः। आदास्यमानो ग्रहीष्यमाणः सन् अजस्य पन्थानम् आवृत्य अवरुध्य तस्थौ। भर्तापि तावत्क्रथकैशिकानाम् अनुष्ठितानन्तरजा विवाहः सत्त्वानुरूपा हरणीकृतश्रीः प्रास्थापयत् राघवमन्वगाच्च। भर्ता इति अनुष्ठितः सम्पादितः अनन्तरजाया अनुजाया विवाहो येन स तथोक्तः। क्रथकैशिकानां देशानां भर्ता स्वामी भोजोऽपि तावत् तदा सत्त्वानुरूपम् उत्साहानुरूपं यथा तथा आसमन्तात् अनेन अनियतवस्तुदानम् इत्यर्थः। हरणं कन्यायै देयं धनम् यौतकादितु यद्देयं सुदायो हरणं च तत् इत्यमरः। आहरणीकृता श्रीः येन तथोक्तः सन् राघवम् अजं प्रास्थापयत् प्रस्थापितवान् स्वयम् अन्वगात् अनुजगाम च। तिस्रस्त्रिलोकप्रथितेन सार्धम् अजेन मार्गे वसतीरुषित्वा तस्मादपावर्तत कुण्डिनेशः पर्वात्यये सोम इवोष्णरश्मेः। तिस्र इति कुण्डिनं विदर्भनगरं तस्येषः भोजः त्रिषु लोकेषु प्रथितेन अजेन सार्धं मार्गे पथि तिस्रः वसतीः रात्रीः उषित्वा स्थित्वा वसती रात्रिवेश्मनोः इत्यमरः। कालाध्वनोरत्यन्तसंयोगे इति द्वितीया। पर्वाच्यये दर्शान्ते उष्णरश्मेः सूर्यात् सोमः चन्द्रः इव तस्मात् अजाद् अपावर्तत तं विसृज्य निवृत्तः इत्यर्थः। प्रमन्यवः प्रागपि कोसलेन्द्रे प्रत्येकमात्तस्वतया बभूवुः अतो नृपाश्चक्षमिरे समेताः स्त्रीरत्नलाभं न तदात्मजस्य। प्रमन्यव इति नृपाः राजानः प्रागपि प्रत्येकम् आत्तस्वतया दिग्विजये गृहीतधनत्वेन कोसलेन्द्रे रघौ प्रमन्यवो रूढवैराः बभूवुः। अतो हेतोः समेताः सङ्गताः सन्तः तदात्मजस्य रघुसूनोः स्त्रीरत्नलाभं न चक्षमिरे
न सेहिरे। तमुद्वहन्तं पथि भोजकन्यां रुरोधराजन्यगणः सदृप्तः बलिप्रदिष्टां श्रियमाददानं त्रैविक्रमं पादमिवेन्द्रशत्रुः। तमिति दृप्तः उद्धतः सः राजन्यगणः राजसङ्घातः भोजकन्याम् उद्वहन्तं नयन्तं तमयं बलिना वैरोचनिना प्रदिष्टां दत्तां श्रियम् आददानं स्वीकुर्वाणं त्रिविक्रमस्य इमं त्रैविक्रमं पादम् इन्द्रशत्रुः प्रह्लादः इव पथि रुरोध। तथा च ब्रह्माण्डपुराणे विरोचनविरोधेऽपि प्रह्लादः प्राक्तनं स्मरन् विष्णोस्तु क्रममाणस्य पादाम्भोजं रुरोधः इति। तस्यास्य रक्षार्थमनल्पयोधम् आदिश्य पित्र्यं सचिवं कुमारः प्रत्यग्रहीत् पार्थिववाहिनीं तां भागीरथीं शोण इवोत्तरङ्गः। तस्या इति स कुमारः अजः तस्याः इन्दुमत्स्याः रक्षार्थम् अनल्पयोधं बहुभटं पितुरागतं पित्र्यम् आप्तमित्यर्थः सचिवमादिश्य आज्ञाप्य तां पार्थिववाहिनीं राजसेनां ध्वजिनी वाहिनी सेना इत्यमरः भागीरथीम् उत्तरङ्गः शोणः शोणाख्यो नद इव प्रत्यग्रहीत् अभियुक्तवान्। पत्तिः पदातिं रथिनं रथेशः तुरङ्गसादीतुरगाधिरूढम् यन्ता गजस्याभ्यपतद्गजस्थं तुल्यप्रतिद्वन्द्वि बभूव युद्धम्। पत्तिरिति पत्तिः पादचारो योद्धा पदातिं पादचारम् अभ्यपतत् पदा पादाभ्याम् अततीति पदातिः पादस्य पत् इत्यादिना पदादेशः पदादिपत्ति पदग पादातिक पदाजयः इत्यमरः। रथेशः रथिकः रथिनं रथारोहम् अभ्यपतत् तुरङ्गसादी अश्वारोहः तुरगाधिरूढम् अश्वारोहम् अभ्यपतत्। रथिनः स्यन्दनारोहाः अश्वारोहास्तु सादिनः इत्यमरः। गजस्य यन्ता हस्त्यारोहः गजस्थं पुरुषम् अभ्यपतत्। इत्थमनेन प्रकारेण तुल्यप्रतिद्वन्द्वी एकजातीयप्रतिभटं युद्धं बभूव। अन्योन्यं द्वन्द्वं कलहः अस्ति येषामिति प्रतिद्वन्द्विनो योधाः द्वन्द्वं कलहयुग्मयोः इत्यमरः। न दत्सु तूर्येष्वविभाव्यवाचः नोदीरयन्ति स्म कुलोपदेशान् बाणाक्षरैरेव परस्परस्य नामोर्जितं चापभृतः शशंसुः। नदत्सु इति तूर्येषु नदत्सु सत्सु अविभाव्यवाचः अनवधार्य गिरः चापभृतः धानुष्काः कुलमुपदिश्यते प्रख्याप्यते यैः ते कुलोपदेशाः तान् कुलनामानि नोदीरयन्ति स्म नोच्चारयामासुः। श्रोतुम् अशक्यत्वात् वाचः नाब्रुवन् इत्यर्थः। किन्तु बाणाक्षरैः बाणेषु लिखिताक्षरैरेव
परस्परस्य अन्योन्यस्य ऊर्जितं प्रख्यातं नाम शशंसुः ऊचुः। उत्थापितः संयतिरेणुरश्वैः सान्द्रीकृतः स्यन्दनवंशचक्रैः विस्तारितः कुञ्जरकर्णतालैः नेत्रक्रमेणोपरुरोध सूर्यम्। उत्थापित इति संयति संग्रामे अश्वैरुत्थापितः स्यन्दनवंशानां रथसमूहानां चक्रैः रथाङ्गैः सान्द्रीकृतः घनीकृतः वंशः पृष्ठास्नि गेहोर्ध्वकाष्ठे वेणौ गणे कुले इति केशवः। कुञ्जरकर्णानां तालैः ताडनैः विस्तारितः प्रसारितः रेणुः नेत्रक्रमेण अंशुकपरिपाट्या। अंशुकमिव इत्यर्थः। स्यात् जटांशुकयोर्नेत्रम् इति। क्रमोऽङ्घ्रौ परिपाट्यां च इति च केशवः। सूर्यम् उपरुरोध आच्छादयामास। मत्स्यध्वजा वायुवशाद्विदीर्णैः मुखैः प्रवृद्धध्वजिनी रजांसि बभुः पिबन्तः परमार्थमत्स्याः पर्याविलानीव नवोदकानि। मत्स्यध्वजा इति वायुवशाद् विदीर्णैः विवृतैर्मुखैः प्रवृद्धानि ध्वजिनी रजांसि सैन्यरेणून् पिबन्तः गृह्णन्तः मत्स्यध्वजा मत्स्याकारा ध्वजाः पर्याविलानि परितः कलुषाणि नवोदकानि पिबन्तः परमार्धमत्स्याः सत्यमत्स्या इव बभुः भान्ति स्म। रथो रथाङ्गध्वनिना विजज्ञे विलोलघण्टाक्वणितेन नागः स्वभर्तृनामग्रहणाद् बभूव सान्द्रे रजस्यात्मपरावबोधः। रथ इति सान्द्रे प्रवृद्धे रजसि रथः रथाङ्गध्वनिना चक्रस्वनेन विजज्ञे ज्ञातः। नागो हस्ती विलोलानां घण्टानां क्वणितेन नादेन विजज्ञे। आत्मपरावबोधः स्वपरविवेकः योधानामिति शेषः। स्वभर्तॄणां स्वस्वामिनां नामग्रहणात् नामोच्चारणात् बभूव। रजोन्धतया सर्वे स्वं परञ्च शब्दादेव अनुमाय प्रजघ्नुः इत्यर्थः। आवृण्वतो लोचनमार्गमाजौ रजोऽन्धकारस्य विजृम्भितस्य शस्त्रक्षताश्वद्विपवीरजन्मा बालारुणोऽभूद्रुधिरप्रवाहः। आवृण्वत इति लोचनमार्गम् आवृण्वतः दृष्टिपथम् उपरुन्धतः आजौ युद्धे विजृम्भितस्य व्याप्तस्य रज एव अन्धकारं तस्य। शस्त्रक्षतेभ्यः अश्वद्विपवीरेभ्यः जन्म यस्य सः तथोक्तः रुधिरप्रवाहः बालारुणः बालार्कः अभूत्। अरुणो भास्करेऽपि स्यात् इत्यमरः। बालविशेषणं रुधिरसावर्ण्यार्थम्। सच्छिन्नमूलः क्षतजेन रेणुः तस्योपरिष्टात् पवनावधूतः अंगारशेषस्य हुताशनस्य पूर्वोत्थितो धूम इवा बभासे।
स इति क्षतजेन रुधिरेण छिन्नमूलः त्याजितभूतलसम्बन्धः इत्यर्थः। तस्य क्षतजस्य उपरिष्टात् पवनावधूतो वाताहतः स रेणुः अंगारशेषस्य हुतासनस्य अग्नेः पूर्वोत्थितो धूम इव आबभासे दिदीपे। प्रहारमूर्च्छापगमे रथस्थाः यन्त्रनुपालभ्य निवर्तिताश्वान् यैः सादिता लक्षितपूर्वकेतून् तानेव सामर्शतया निजघ्नुः। प्रहारेति रथस्थाः रथिनः प्रहारेण या मूर्च्छा तस्याः अपगमे सति मूर्छितानाम् अन्यत्र नीत्वा संरक्षणं सारथिधर्म इति कृत्वा निवर्तिताश्वान् यन्त्रून् सारथीन् उपालभ्य असाधुकृतम् इति अधिक्षिप्य पूर्वं यैः स्वयं साधिता हताः लक्षितपूर्वकेतून् पूर्वदृष्टैः केतुभिः प्रत्यभिज्ञातान् इत्यर्थः। तानेव सामर्शतया सकोपत्वेन हेतुना निजघ्नुः प्रजह्रुः। अप्यर्धमार्गे परबाणलूनाः धनुर्भृतां हस्तवतां पृषत्काः सम्प्रापुरेवात्मजवानुवृत्त्या पूर्वार्धभागैः फलिभिः शरव्यम्। अपि इति अर्धश्च असौ मार्गश्च तस्मिन् अर्धमार्गे परेषां बाणैः लूनाः छिन्नाः अपि हस्तवतां कृतहस्तानां धनुर्भृतां पृषत्काः शराः आत्मजवानुवृत्त्या स्ववेगानुबन्धेन हेतुना फलिभिः लोहाग्रवद्भिः सस्यबाणाग्रयोः फलमिति विश्वः पूर्वार्धभागैः शृणातीति शरौः। तस्मै हितं शरव्यं लक्ष्यम् उगवादिभ्यो यत् इति यत्प्रत्ययः लक्ष्यं लक्ष्यं शरव्यं च इत्यमरः। सम्प्रापुरेव न तु मध्ये पतिता इत्यर्थः। आधोरणानां गजसन्निपाते शिरांसि चक्रैर्निशितैः क्षुराग्रैः हृतान्यपिष्येन नखाग्रकोटिव्यासक्तकेशानि चिरेण पेतुः। आधोरणानामिति गजसन्निपाते गजयुद्धे निशितैः अत एव क्षुराग्रैः क्षुरस्य अग्रमिव अग्रं येषां तैः चक्रैः आयुधविशेषैः हृतानि छिन्नान्यपि सेनानां पक्षिविशेषाणां पक्षीस्येनः इत्यमरः। नखाग्रकोटिषु व्यासक्ताः केशाः येषां तानि आधोरणानां हस्त्यारोहाणाम् आधोरणा हस्तिपका हस्त्यारोहा निषादिनः इत्यमरः। शिरांसि चिरेण पेतुः पतितानि शिरःपातात् प्रागेव आरुह्य पश्चात् उत्पततां पक्षिणां नखेषु केशसङ्गः चिरपातहेतुरिति भावः। पूर्वं प्रहर्ता न जघान भूयः प्रतिप्रहाराक्षममश्वसादी तुरङ्गमस्कन्धनिषण्णदेहं प्रत्याश्वसन्तं रिपुमाचकाङ्क्ष। पूर्वमिति पूर्वं प्रथमं प्रहर्ता अश्वसादी तौरङ्गिकः प्रतिप्रहारे अक्षमं
అశక్తం తురంగమస్కంధే నిషణ్ణదేహం మూర్ఛితం ఇత్యర్థః. రిపుం భూయో న జఘాన పునర్న ప్రజహార కింటు ప్రత్యాశ్వసంతం పునరుజ్జీవంతం ఆచకాంక్ష. నాయుధ వ్యసనం ప్రాప్తం నార్తం నాతి పరీక్షతం ఇది నిషేధాదితి భావః. తనుత్యజాం వర్మభృతాం వికోశైః బృహత్సుదంతేష్వసిభిః పతద్భిః ఉద్యంతమగ్నిం శమయాం బభూవుః గజా వివిఘ్నాః కరశీకరేణ. తనుత్యజామితి తనుత్యజాం తనుషు నిస్పృహాణామిత్యర్థః. వర్మభృతాం కవచినాం సంబంధిభిః బృహత్సు దంతేషు పతద్భిః అత ఏవ వికోశైః పిధానాత్ ఉద్ధృతైః. కోశోస్త్రీ కుడ్మలే ఖడ్గ పిధానే ఇత్యమరః. అసిభిః ఖడ్గైః ఉద్యంతం ఉత్థితం అగ్నిం వివిఘ్నా భీతా గజాః కరశీకరేణ శుండాదండజలకణేన శమయాం బభూవుః శాంతం చక్రుః. శిలీముఖోత్కృత్తశిరః ఫలాఢ్యాః చ్యుతైః శిరస్త్రైశ్చషకోత్తరేవ రణక్షితిశోణితమద్యకుల్యా రరాజమృత్యోరివ పానభూమిః. శిలీముఖ ఇతి శిలీముఖైః బాణైః ఉత్కృత్తాని శిరాంస్యేవ ఫలాని తైః ఆఢ్యా సంపన్నా చ్యుతైః భ్రష్టైః శిరాంసి త్రాయంతే ఇతి శిరస్త్రాణి శీర్షణ్యాని. శీర్షణ్యం చ శిరస్త్రే అథ ఇత్యమరః. తైః చషకోత్తరా చషకః పానపాత్రముత్తరం యస్యాం సా ఇవ చషకోస్త్రీ పానపాత్రం ఇత్యమరః. శోణితాన్యేవ మద్యం తస్య కుల్యాః ప్రవాహాః యస్యాం సా కుల్యాల్పా కృత్రిమా సరిత్ ఇత్యమరః. రణక్షితిః యుద్ధభూమిః మృత్యోః పానభూమిరివ రరాజ. ఉపాంతయోర్నిష్కుషితం విహంగైః ఆక్షిప్యతేభ్యః పిషితప్రియాపి కేయూరకోటిక్షతతాలుదేశా శివా భుజచ్ఛేదమపాచకార. ఉపాంతయోరితి ఉపాంతయోః ప్రాంతయోః విహంగైః పక్షిభిః నిష్కుషితం ఖండితం ఇన్నిష్ఠాయాం ఇతి ఇడాగమః. భుజచ్ఛేదం భుజఖండం తేభ్యః విహంగేభ్యః ఆక్షిప్య ఆచ్ఛిద్య పిషితప్రియా మాంసప్రియాపి శివా క్రోష్ట్రీ. శివః కీలః శివా క్రోష్ట్రీ ఇతి విశ్వః. కేయూరకోట్యా అంగదాగ్రేణ ఛతః తాలుదేశో యస్యాః సా సతీ అపాచకార అపసారయామాస. కిరతేః కరోతేర్వా లిట్. కశ్చిద్విషద్ఖడ్గహృతోత్తమాంగః సద్యో విమానప్రభుతాముపేత్య వామాంగసంసక్తసురాంగనస్వం నృత్యత్కబంధం సమరే దదర్శ. కశ్చిదితి ద్విషతః ఖడ్గేన హృతోత్తమాంగః ఛిన్నశిరాః కశ్చిద్వీరః సద్యః విమానప్రభుతాం విమానాధిపత్యం దేవత్వమిత్యర్థః. ఉపేత్య ప్రాప్య వామాంగసంసక్తా సవ్యోత్సంగసంగినీ సురాంగనా యస్య స తథోక్తః సన్ సమరే నృత్యత్
స్వయం స్వం నిజం కబంధం విశిరస్కం కలేవరం దదర్శ. కబంధో స్త్రీ క్రియాయుక్తం అపమూర్ధ కలేవరం ఇత్యమరః. అన్యోన్యసూతోన్మథనాదభూతాం తావేవ సూతౌ రథినౌ చ కౌచిత్ వ్యశ్వౌ గదావ్యాయతసం ప్రహారౌ భగ్నాయుధౌ బాహువిమర్దనిష్ఠౌ. అన్యోన్యేతి కౌచిద్ వీరౌ అన్యోన్యస్య సూతయోః సారథ్యోః ఉన్మథనాత్ నిధనాత్ తౌ ఏవ సూతౌ రథినౌ యోద్ధారౌ చ అభూతాం. తౌ ఏవ వ్యశ్వౌ నష్టాశ్వౌ సంతౌ గదాభ్యాం వ్యాయతః దీర్ఘః సంప్రహారః యుద్ధం యయోః తౌ అభూతాం. తతో భగ్నాయుధౌ భగ్నగదౌ సంతౌ బాహువిమర్దే నిష్ఠా నాశః యయోః తౌ బాహుయుద్ధసక్తౌ అభూతాం. నిష్ఠా నిష్పత్తినాశాంతాః ఇత్యమరః. పరస్పరేణ క్షతయోః ప్రహర్త్రోః ఉత్క్రాంతవాయువోః సమకాలమేవ అమర్త్యభావేపి కయోశ్చిదాసీత్ ఏకాప్సరః ప్రార్థితయోర్వివాదః. పరస్పరేణేతి పరస్పరేణ అన్యోన్యం క్షతయోః క్షతతన్వోః సమకాలం ఏకకాలం యథా తథా ఉత్క్రాంతవాయువ్యోః యుగపద్ ఉద్గతప్రాణయోః ఏకైవ అప్సరాః ప్రార్థితా యాభ్యాం తయోః ఏకాప్సరః ప్రార్థితయోః ప్రార్థితైకాప్సరసోః ఇత్యర్థః. వా ఆహితాజ్ఞాదిషు ఇతి పరనిపాతః. అథవా ఏకస్యాం అప్సరసి ప్రార్థితం ప్రార్థనాయయోః ఇతి విగ్రహః. స్త్రియాం బహుషు అప్సరసః ఇతి బహుత్వాభిధానం ప్రాయికం. కయోశ్చిత్ ప్రహర్త్రోః యోధయోః అమర్త్యభావే అపి దేవత్వే అపి వివాదః కలహః ఆసీత్. ఏకామిషాభిలాషో హి మహద్వైరబీజమితి భావః. వ్యూహావుభౌ తావితరేతరస్మాత్ భంగం జయం చాపతురవ్యవస్థం పశ్చాత్ పురో మారుతయోః ప్రవృద్ధౌ పర్యాయవృత్యేవ మహార్ణవోర్మి. వ్యూహావితి తౌ ఉభౌ వ్యూహౌ సేనాసంఘాతౌ వ్యూహస్తు బలవిన్యాసః ఇత్యమరః. పశ్చాత్ పురశ్చ యౌ మారుతౌ తయోః పర్యాయవృత్యా క్రమవృత్యా ప్రవృద్ధౌ మహార్ణవోర్మి ఇవ. ఇతరేతరస్మాత్ అన్యోన్యస్మాత్ అవ్యవస్థం వ్యవస్థారహితం అనియతం జయం భంగం పరాజయం చ ఆపతుః ప్రాప్తవంతౌ. పరేణ భగ్నేపి బలే మహౌజాః యయావజః ప్రత్యరిసైన్యమేవ ధూమో నివర్త్యేత సమీరణేన యతస్తు కక్షస్తత ఏవ వన్హిః. పరేణేతి బలే స్వసైన్యే పరేణ పరబలేన భగ్నే అపి మహౌజాః మహాబలః అజః అరిసైన్యం ప్రత్యేవ యయౌ. తథా హి సమీరణేన వాయునా ధూమో నివర్త్యేత కక్షాత్ అపసార్యేత. వర్తతేః న్యంతాత్ కర్మణి సంభావనాయాం లింగ్. వహ్నిస్తు యతః యత్ర కక్షస్తృణం కక్షౌ తు తృణవిరుధౌ ఇత్యమరః.
तत एव तत्रैव प्रवर्तते इति शेषः सार्वविभक्तिकः तसिः रथी निषङ्गी कवची धनुष्मान् दृप्तः स राजन्यकमेकवीरः निवारयामास महावराहः कल्पक्षयोद्वृत्तमिवार्णवाम्भः रथीति रथी रथारूढो निषङ्गी तूणीरवान् तूणोपसङ्गा तूणीरनिषङ्गा इषुधिः द्वयोः इत्यमरः कवची वर्मधरः धनुष्मान् धनुर्धरः द्रुप्तः रणद्रुप्तः एकवीरः असहायशूरः सः अजः राजन्यकं राजसमूहं गोत्रोच्छ इत्यादिना उयि प्रत्ययः महावराहः वराहावतारो विष्णुः कल्पक्षये कल्पान्तकाले उद्वृत्तम् उद्वेलम् अर्णवाम्भ इव निवारयामास स दक्षिणं तूणमुखेन वामं व्यापारयन् हस्तमलक्ष्यताजौ आकर्णकृष्टा सकृदस्य योद्धुः मौर्वीव बाणान् सुषुवे रिपुघ्नान् स इति सः अजः आजौ संग्रामे दक्षिणं हस्तं तूणमुखेन निषङ्गविवरेण वामम् अतिसुन्दरम् वामं सव्ये प्रतीपे च द्रविणे च अतिसुन्दरे इति विश्वः व्यापारयन् अलक्ष्यता शरसन्धानादयस्तु दुर्लक्षा इत्यर्थः सकृत् आकर्णकृष्टा योद्धुः अस्य अजस्य मौर्वी ज्ञा रिपून् घ्नन्ति इति रिपुघ्नाः तान् अमनुष्यकर्तृके च इति ठक् प्रत्ययः बाणान् सुषुव इव सुषुवे किमु इत्युत्प्रेक्षा स रोषदष्टाधिकलोहितोष्ठैः व्यक्तोर्ध्वरेखा भ्रुकुटीर्वहद्भिः तस्तारगां भल्लनिकृत्तकण्ठैः हुङ्कारगर्भैर्द्विषतां शिरोभिः स इति सः अजः रोषेण दष्टा अत एव अधिकलोहिता ओष्ठाः येषां तानि तैः व्यक्ता ऊर्ध्वा रेखा यासां ता भ्रुकुटीः भ्रूभङ्गान् वहद्भिः भल्लनिकृत्ता बाणविशेषच्छिन्नाः कण्ठा येषां तैः हुङ्कारगर्भैः सहुङ्कारैः हुङ्कुर्वद्भिः इत्यर्थः द्विषतां शिरोभिः गां भूमिं तस्तार छादयामास सर्वैर्बलाङ्गैर्द्विरदप्रधानैः सर्वायुधैः कण्टकभेदिभिश्च सर्वप्रयत्नेन च भूमिपालाः तस्मिन् प्रजह्रुः युधि सर्व एव सर्वैरिति द्विरदप्रधानैः गजमुख्यैः सर्वैर्बलाङ्गैः सेनाङ्गैः हस्त्यश्वरथपादातं सेनाङ्गं स्यात् चतुष्टयम् इत्यमरः कङ्कटभेदिभिः कवचभेदिभिः पुरश्चदः कङ्कटको अजगरः कवचोऽस्त्रियाम् इत्यमरः सर्वायुधैश्च बाह्यबलमुक्त्वा आन्तरमाः सर्वप्रयत्नेन च सर्वे एव भूमिपालाः युधि तस्मिन् अजे प्रजह्रुः तं प्रजह्रुः इत्यर्थः सर्वत्र सर्वकारकशक्तिसम्भवात्
कर्मणः अपि अधिकरणविवक्षायां सप्तमी तदुक्तम् अनेकशक्तियुक्तस्य विश्वस्यानेककर्मणः सर्वदा सर्वथा भावात् क्वचित् किञ्चित् विवक्ष्यते इति। सोऽस्त्रव्रजैश्छन्नरथैः परेषाम् ध्वजाग्रमात्रेण बभूव लक्ष्यः निहारमग्नो दिनपूर्वभागः किञ्चित् प्रकाशेन विवस्वतेव। स इति परेषां द्विषाम् अस्त्रव्रजैः छन्नरथः सः अजः नीहारैः हिमैः मग्नः दिनपूर्वभागः प्रातःकालः किञ्चित् प्रकाशेन ईषद्लक्ष्येण विवस्वता इव ध्वजाग्रमात्रेण लक्ष्यो बभूव। ध्वजाग्रादन्यत् न किञ्चित् लक्ष्यते स्म इत्यर्थः। प्रियं वदात् प्राप्तमसौ कुमारः प्रायुङ्क्तराजस्वधिराजसूनुः गान्धर्वमस्त्रं कुसुमास्त्रकान्तः प्रस्वापनं स्वप्ननिवृत्तलौल्यः। प्रियं वदादिति कुसुमास्त्रकान्तः मदनसुन्दरः स्वप्ननिवृत्तलौल्यः स्वप्नवितृष्णः जागरूकः इत्यर्थः। असौ कुमारः अजः प्रियं वदात् पूर्वोक्तात् गन्धर्वात् प्राप्तं गान्धर्वं गन्धर्वदेवताकं सास्यदेवता इत्यण् प्रस्वापयतीति प्रस्वापनं निद्राजनकमस्त्रं राजसु प्रयुक्तवान्। ततो धनुष्कर्षणमूढहस्तम् एकांसपर्यस्तशिरस्त्रजालम् तस्थौ ध्वजस्तम्भनिषण्णदेहम् निद्राविधेयम् नरदेवसैन्यम्। तत इति ततः धनुष्कर्षणे चापकर्षणे मूढहस्तम् अव्यापृतहस्तम् एकस्मिन्नंसे पर्यस्तं स्रस्तं चिरस्त्राणां शीर्षण्यानां जालं समूहो यस्य तत् ध्वजस्तम्भेषु निषण्णाः अवष्टब्धाः देहाः यस्य तत् नरदेवानां राज्ञां सेना एव सैन्यम् चातुर्वर्ण्यादित्वात् स्वार्धे श्यञ् प्रत्ययः निद्राविधेयम् निद्रापरतन्त्रम् तस्थौ। ततः प्रियोपात्तरसे धरोष्ठे निवेश्य दध्मौ जलजं कुमारः तेन स्वहस्तार्जितमेकवीरः पिबन् यशो मूर्तमिवाबभासे। तत इति ततः कुमारः अजः प्रियया इन्दुमत्या उपात्तरसे आस्वादितमाधुर्ये अतिश्लाघ्ये इति भावः। अधरोष्ठे जलजं शङ्खं निवेश्य जलजं शङ्खपद्मयोः इति विश्वः दध्मौ मुखमारुतेन पूरयामास तेन ओष्ठनिविष्टेन शङ्खेन एकवीरः सः स्वहस्तार्जितं मूर्तं मूर्तिमद्यशः पिबन्निव आबभासे। यशसः शुभ्रत्वादिति भावः। शङ्खस्वनाभिज्ञतया निवृत्ताः तं सन्नशत्रुं ददृशुः स्वयोधाः निमीलितानामिव पङ्कजानां मध्ये स्फुरन्तं प्रतिमाशशाङ्कम्। शङ्खेति
शङ्खस्वनस्य अजशङ्खध्वनेः अभिज्ञतया प्रत्यभिज्ञातत्वात् निवृत्ताः प्राक् पलाय्य सम्प्रति प्रत्यागताः स्वयोधाः सन् अशत्रुं निद्राणशत्रुं तमयम् निमीलितानां मुकुलितानां पङ्कजानां मध्ये स्फुरन्तं प्रतिमा च असौ शशाङ्कश्च तं प्रतिमाशशाङ्कं प्रतिबिम्बचन्द्रमिव ददृशुः सशोणितैस्तेन शिलीमुखाग्रैः निक्षेपिताः केतुषु पार्थिवानाम् यशोहृतं सम्प्रति राघवेण न जीवितं वः कृपयेति वर्णाः सशोणितैरिति सम्प्रति राघवेण रघुपुत्रेण पूर्वं रघुना इति भावः। हे राजानः वो युष्माकं यशो हृतं जीवितं तु कृपया न हृतं न तु अशक्त्या इति भावः। इत्येवं रूपा वर्णाः एतदर्थप्रतिपादकं वाक्यमित्यर्थः। सशोणितैः शोणितदिग्धैः शिलीमुखाग्रैः बाणाग्रैः साधनैः तेन अजेन प्रयोजककर्त्रा पार्थिवानां राज्ञां केतुषु ध्वजस्तम्भेषु निक्षेपिताः प्रयोज्यैः अन्यैः निवेशिताः लेखिता इत्यर्थः। क्षिपतेर्न्यन्तात् कर्मणि क्तः। स चापकोटीनिहितैकबाहुः शिरस्त्रनिष्कर्षणभिन्नमौलिः ललाटबद्धश्रमवारिबिन्दुः भीतां प्रियामेत्यवचो बभाषे। स इति चापकोट्यां निहितः एकबाहुः येन सह शिरस्त्रस्य निष्कर्षणेन अपनयनेन भिन्नमौलिः श्लथकेशबन्धः चूडा किरीटं केशाश्च संयता मौलयस्त्रयः इत्यमरः ललाटे बद्धाः श्रमवारिबिन्दवः यस्य सः अजः भीतां प्रियाम् इन्दुमतीम् एत्य आसाद्य वचो बभाषे। इतः परान् अर्भकहार्यशस्त्रान् वैदर्भिपश्यानुमता मयासि एवं विधेनाहवचेष्टितेन त्वं प्रार्थ्यसे हस्तगता ममैभिः। इत इति हे वैदर्भि इन्दुमति इतः इदानीम् अर्भकहार्यशस्त्रान् बालकापहार्य आयुधान् परान् शत्रून् पश्य मया अनुमतासि द्रष्टुमिति शेषः। एभिर्नृपैः एव एवं विधेन निद्रारूपेण आहवचेष्टितेन रणकर्मणा मम हस्तगता। हस्तगतवत् दुर्ग्रहा इत्यर्थः। त्वं प्रार्थ्यसे अपजिहीर्ष्यसे इत्यर्थः। एवं विधेन इत्यत्र स्वहस्तनिर्देशेन सोपहासम् उवाच इति द्रष्टव्यम्। तस्याः प्रतिद्वन्द्विभवाद्विषादात् सद्यो विमुक्तं मुखमाबभासे निःश्वासबाष्पापगमात् प्रपन्नः प्रसादमात्मीयमिवात्मदर्शः। तस्या इति प्रतिद्वन्द्विभवात् विपूत्थात् विषादात् दैन्यात् सद्यः विमुक्तं तस्याः मुखम्। निःश्वासस्य यः बाष्पः ऊष्मा
बाष्पो नेत्रजलोष्मणोः इति विश्वः तस्य अपगमात् हेतोः आत्मीयं प्रसादं नैर्मल्यं प्रपन्नः प्राप्तः आत्मा स्वरूपं दृश्यते अनेन इति आत्मदर्शः दर्पण इव आबभासे। हृष्टापि साह्री विजिता न साक्षात् वाग्भिः सखीनां प्रियमभ्यनन्दत् स्थलीनवाम्भः पृषताभिवृष्टा मयूरकेकाभिरिवाभ्रवृन्दम्। हृष्टेति सा इन्दुमती हृष्टापि पत्युः पौरुषेण प्रमुदितापि ह्रिया विजिता यतः अतः प्रियम् अजं साक्षात् स्वयं नाभ्यनन्दत् न प्रशंसा किन्तु नवैः अम्भपृषतैः पयोबिन्दुभिः अभिवृष्टा अभिषिक्ता स्थली अकृत्रिमा भूमिः जानपदकुण्डगोणस्थल इत्यादिना अकृत्रिमार्थे क्नीस् अभ्रवृन्दं मेघसङ्घं मयूरकेकाभिः इव सखीनां वाग्भिः अभ्यनन्दत्। इति शिरसि स वामं पादमाधाय राज्ञाम् उदवहदनवद्यां तामवद्यादपेतः रथतुरगरजोभिस्तस्य रूक्षालकाग्रा समरविजयलक्ष्मीः सैव मूर्ता बभूव। इति नोद्यते नोच्यते इति अवद्यं गर्ह्यम् अवद्यपण्य इत्यादिना निपातः कुपूय कुत्सिता अवद्य घेट गर्ह्याणकाः समाः इत्यमरः तस्माद् अपेतः रहितः निर्दोषः इत्यर्थः। सः अजः इति राज्ञां शिरसि वामं पादमाधाय अनवद्याम् अदोषां ताम् इन्दुमतीम् उदवहत् उपानयत् आत्मसाच्चकार इत्यर्थः। अयमर्थः तमुद्वहन्तं पथि भोजकन्याम् इत्यत्र न श्लिष्टः। तस्य अजस्य रथतुरगाणां रजोभिः रूक्षाणि परुषाणि अलकाग्राणि यस्याः सा इन्दुमती एव मूर्ता मूर्तिमती समरविजयलक्ष्मीर्बभूव। एतद् लाभात् अन्यः कः विजयलक्ष्मीलाभः इत्यर्थः। प्रथमपरिगतार्थस्तं रघुः सन्निवृत्तं विजयिनमभिनन्द्य श्लाघ्यजाया समेतं तदुपहितकुटुम्बः शान्तिमार्गोत्सुकोऽभूत् न हि सति कुलधुर्ये सूर्यवंश्याः गृहाय। प्रथमेति प्रथमम् अजागमनात् प्रागेव परिगतः ज्ञातः अर्थः विवाहविजयरूपो येन सह प्रथमपरिगतार्थः रघुः विजयिनं विजययुक्तं श्लाघ्यजायासमेतं सन्निवृत्तं प्रत्यागतं तमजम् अभिनन्द्य तस्मिन् अजे उपहितकुटुम्बः सन् सुतविन्यस्तपत्नीकः इति याज्ञवल्क्यस्मरणादिति भावः। शान्तिमार्गे मोक्षमार्गे उत्सुकः अभूत् तथा हि कुलधुर्ये कुलधुरन्धरे सति सूर्यवंश्याः गृहाय गृहस्थाश्रमाय न भवन्ति इति महामहोपाध्याय कोलाचल मल्लिनाथ सूरि विरचितया संजीवनी समाख्यया व्याख्यया समेतः
महाकवि श्रीकालिदासकृतौ रघुवंशे महाकाव्ये अजेन इन्दुमती पाणिग्रहणो नाम सप्तमः सर्गः।